ಕೃಷ್ಣ ಗುರುವಾಯೂರಪ್ಪ ನಾರಾಯಣ ನಾರಾಯಣ ನಾರಾಯಣ. ಯಾನವಾರ್ತಾಂ ಪ್ರಶಮಾರ್ತಾಗ ಪಶುಪಾಲ ಬಾಲಿಕಾಸ್ತಾಗ ಕಿಮಿದಂ ಕಿಮಿದಂ ಕಥನ್ ವಿತೀಮಾಗ ಸಮವೇದಾಗ ಪರಿದೇವಿ ಧಾನ್ಯ ಕುರುವನ್ ಕರುಣಾನಿಧಿರೇಶ ನಂದ ಸೂನು ಕಥಮಸ್ಮಾನ್ ವಿಸೃಜೇದ ನನ್ಯನಾಥಾಗ ಪತನಃ ಕಿಮು ದೈವಮೇವಮಾಸೀತ್ ಇತಿ ತಾಸ್ವಗತಮಾನಸ ವಿಲೇಪು ಚರಮ ಪ್ರಹರೆ ಪ್ರತಿಷ್ಠಮಾನಃ ಸಹ ಪಿತ್ರಾನಿಜ ಮಿತ್ರ ಮಂಡಲೈಶ್ಚ ಪರಿತಾಪಭರಂ ಮಿತಂ ವಿನೀನಾಂ ಶಮಯಿಷ್ಯನ್ ದಿವ್ಯಮುಚ ಸಖಾಯಮೇಕಂ ಅಚಿರಾದುಪಯಾಮಿ ಸನ್ನಿಧಿಂಬೋ ಭವಿತಾ ಸಾಧುಮಯೈವ ಸಂಗಮ ಶ್ರೀ ಅಮೃತಾಭುನಿಧೌ ನಿಮಜ್ಜಯಿಷ್ಯೇ ದ್ರುತಮಿತ್ಯಾಶ್ವಸಿತವಧೂರಕಾರ್ಷೀ ಸವಿಷಾದಭರಂ ಸಯಾಚ್ಞಮುಚ್ಚೈ ಅಧಿದೂರಂ ವನಿತಾಭಿರೀಕ್ಷ್ಯಮಾಣಃ ಮೃದು ತತ್ತಿಶಿ ಪಾತಯನ್ನ ಪಾಂಗಾನ್ ಸಬಲೋ ಕ್ರೂರರಥೇನ ನಿರ್ಗತೋ ಭೂ ಅನಸಾ ಬಹುಳೇನ ವಲ್ಲವಾನಾಂ ಮನಸಾ ಚಾನುಗತೋಥ ವಲ್ಲಭಾನಾಂ ವನಮಾರ್ತ ಮೃಗಂ ವಿಷಣ್ಣ ವೃಕ್ಷಂ ಸಮಧೀತೋ ಯಮುನಾ ತಟೀಮಯಾಸೀ ನಿಯಮಾಯ ನಿಮಜ್ಜ ವಾರಿಣಿ ತ್ವಾಂ ಅಭಿವೀಕ್ಷ್ಯಾಧರತೆ ಬಿಗಾಂಧಿನೇಯಃ ವಿವಶೋ ಜನಿಕಿನ್ ವಿದಂ ವಿಭೋಸ್ತೆ ನನು ಚಿತ್ರಂ ತ್ವವಲೋಕನಂ ಸಮಂತಾತ್ ಪುನರೇಶ ನಿಮಜ್ಜ ಪುಣ್ಯಶಾಲಿ ಪುರುಷಂ ತ್ವಾಂ ಪರಮಂ ಭುಜಂಗಭೋಗೇ ಅರಿಕಂಬುಗದಾಂಬುಜೈ ಸ್ಫುರಂತಂ ಸುರಸಿಸ್ತೌಘ ಪರೀತಮಾಲುಲೋಕೆ ಸತದಾ ಪರಮಾತ್ಮ ಸೌಖ್ಯ ಸಿಂಧೌ ವಿನಿಮಗ್ನ ಪ್ರಣುವನ್ ಪ್ರಕಾರ ಭೇದೈ ಅವಿಲೋಕ್ಯ ಪುನಶ್ಚ ಹರ್ಷ ಸಿಂಧೋ ಅನುವೃತ್ಯ ಬುಳಗಾವೃತೋ ಯಯೌನ್ವಾಂ ಕಿಮು ಶೀತಳಿ ಮಾ ಮಹಾಂಜಲೇಯತ್ ಉಳಕೋಸಾ ವಿಧಿ ಚೋದಿತೇನ ತೇನ ಅಧಿಗರ್ಷ ನಿರುಪ್ತರೆಣ ಸಾರ್ಥಂ ರಥವಾಸಿ ಪವನೇಶ ಬಾಹಿ ಮಾಂ ತ್ವಂ. ಮಧುರಾಂಬಿನಾರ್ಥ ವಿಗಮೇ ತತ್ರಾಂತರಸ್ಮಿನ್ ವಸನ್ ಆರಾಮೇ ವಿಹಿತಾಚರ ಸಖಿ ಜನೈರ್ಯಾದ ಪುರಿ ಮೀಕ್ಷಿತುಂ ಪ್ರಾಪೋ ರಾಜಪಥಂ ಚಿರಶ್ರುತಿ ಧೃತಂ ವ್ಯಾಲೋಕ ಕೌತೂಹಲ ಸ್ತ್ರೀ ಪುಂಸೋದ್ಯದ ಗಣ್ಯ ಪುಣ್ಯ ನಿಗಳೈರಾಕೃಷ್ಯಮಾಣೋ ನುಕಿಂ ತ್ವತ್ಪಾದ್ಯುತಿವತ್ಸರಾಗ ಸುಭಗ ಸ್ವನ್ಮೂರ್ತಿವತ್ಯೋಷಿತ ಸಂಪ್ರಾಪ್ತ ವಿಲಸದ್ವಯೋಧರ ರುಚೋ ಲೋಲಭವತ್ ದೃಷ್ಟಿವತ್ ಹಾರಿಣ್ಯಸ್ತ್ವಧುರಸ್ಥಲೀವದ್ ಅಯಿತೇ ಮಂದಸ್ಮಿತ ಪ್ರೌಢಿವತ್
నైర్మల్యోల్లసితాః కజౌఘరుచివత్తాజత్కలాపాశ్రితాః తాజామాగలయన్నమాగవలనైర్మోదం ప్రహర్షాద్భుత వ్యాలోలేషు జనేషు తత్ర రజకం కంచిత్పటీం ప్రార్థయన్ కస్తే దాస్యతి రాజకీయవసనం యాగీతి తేనోదితః సద్యస్తస్య కరేణ శీర్షమహృతాః సోప్యాపపుణ్యాం గతిం భూయో వాయకమేకమాయతమతిం తోషేణ వేషోచితం దాశ్వాంసం స్వపదం నినేథ సుకృతం కో వేద జీవాత్మనాం మాలాభిస్తవకైః స్తవైరపి పునర్మాలా కృతా మానితో భక్తిం తేన వృతాం దిదేశిథ పరాం లక్ష్మీం చ లక్ష్మీపతే కుబ్జామబ్జ విలోచనాం పథి పునర్దృష్ట్వాంగరాగే తయా దత్తే సాధు కిలాంగరాగం అదదాస్తస్య మహాంతం హృది చిత్తస్థా మృజుతామథ ప్రథయితుం గాత్రేపి తస్యాః స్ఫుటం గృహ్ణన్ మంచుకరేణ తాం ఉదనయస్తావజ్జగత్ సుందరీం తావన్నిశ్చిత వైభవాస్తవ విభోనాత్యంత పాపాజనాః యత్కించిత్ దదతే స్మ శక్త్యనుగుణం తాంబూలమాల్యాదికం గృహ్ణానః కుసుమాది కించన తదా మార్గే నిబద్ధాంజలిః నాదిష్టం వతః యదోద్య విపులామార్తిం వ్రజామి ప్రభో ఏష్యామీది విముక్తయాపి భగవన్నాలేపదాత్ర్యాతయా దూరాకాతరయా నిరీక్షిత గతిస్త్వం ప్రావిశో గోపురం ఆఘోషానుమితత్వదాగమ మహాహర్షోల్లదేవకీ వక్షోజ ప్రగణద్వయోరసమిషాత్ త్వత్కీర్తిరంతర్గత ఆవిష్టో నగరీ మహోత్సవతీం కోదండశాలాం వ్రజన్ మాధుర్యేణ ను తేజసాను పురుషైగీ దూరేణ దత్తాంతరః శ్రద్భిర్భూషితమర్చితం వరధనుర్మామే దివాదాత్మురః ప్రాగృణ్ణాః సమరోపయః కిల సమాక్రాక్షీరభాంక్షీరపి స్వకం సక్షపణోత్సవస్య పురదః ప్రారంభతూర్యోపమః చాపధ్వంస మహాధ్వనిస్తవ విభో దేవానరో మాంచయత్ కంసస్యాపి చ వేవధుస్తదుదితః కోదండఖండద్వయీ చండాభ్యాహతరక్షి పూరుషరవైః ఉత్కూలితో భూత్వయా శిష్టైర్దుష్టజనైశ్చ దృష్టమహిమా ప్రీత్యా చ భీత్యా తతః సంపశ్యన్ పుర సంపదం ప్రవిచరన్ సాయం గతో వాటికాం శ్రీదాంనా సహ రాధిక విరహజం ఖేదం వదన్ ప్రస్వపన్ ఆనందన్నవతార కార్యఘటనాద్ వాతేశ సంరక్షమాం. సంత్రస్త భోజ క్షితిపతి వచస ప్రస్తుతే మల్లతూర్యే సంఖే రాజ్ఞా చ మంజానభియయుషిగతే నందగోపేపి గర్మ్యం కంసే సౌధాధిరూఢే త్వమపి సగ బల సానుగశ్చారువేషో రంగద్వారం గదో భూః ఉపిత కువలయా పీడనాగవలీఢం పాపిష్టాపేహి మార్గాద్ ధృతమితి వచసా నిష్ఠుర క్రుద్ధ బుద్ధే అంబష్ఠస్య ప్రణోదాద్ అధిక జవజుషా హస్తినా గృహ్యమాణగా కళిముక్తోథ గోపీ కుచకలశ చిరస్పర్ధినం కుంభమస్య
ಸ್ಯಾಲಿಯಥಾಸ್ತ್ವಂ ಶರಣಭುವಿ ಪುನರ್ನಿರ್ಗತೋ ವಲ್ಕುಹಾಸಿ ಹಸ್ತ ಪ್ರಾಪ್ಯೋಪ್ಯಗಮ್ಯೋ ಝಟಿತಿ ಮುನಿಜನಸ್ಯೇವ ಧಾವನ್ ಗಜೇಂದ್ರಂ ಕ್ರೀಡನ್ನಾಪತ್ಯ ಭೂಮೌ ಪುನರಭಿಪದತಸ್ತಸ್ಯ ದಂತಂ ಸಜೀವಂ ಮೂಲಾದುನ್ಮೂಲ್ಯ ತನ್ಮೂಲಗ ಮಹಿತ ಮಗ ಮೌಕ್ತಿಕಾನ್ಯಾತ್ಮಮಿತ್ರೇ ಪ್ರದಸ್ತ್ವಂ ಆರಮೇಭಿಃ ಲಲಿತ ವಿರಜಿತಂ ರಾಧಿಕಾಯೈತಿ ಶೇತಿ ಗೃಹ್ಣಾನಂ ದಂತಮಂ ಸೇಯುತಮಥ ಹಲಿನಾರಂಗ ಮಂಗಾವಿಶಂತಂ ತ್ವಾಂ ಮಂಗಳ್ಯಾಂಗ ಭಂಗೀರಭಸಕೃತ ಮನೋಲೋಚನ ವೀಕ್ಷ್ಯ ಲೋಕಗ ಹಂಗೋ ಧನ್ಯೋನು ನಂದೋ ನಹಿ ನಗಿ ಪಶುಪಾಲಾಂಗನ ನೋ ಯಶೋದ ನೋ ನೋ ಧನ್ಯೇ ಕ್ಷಣ ಸ್ಮಃ ತ್ರಿಜಗತಿ ವಯಮೇ ವೇದಿ ಸರ್ವೇಶ ಶಂಸು ಪೂರ್ಣಂ ಬ್ರಹ್ಮೈವ ಸಾಕ್ಷಾತ್ ನಿರವಧಿ ಪರಮಾನಂದ ಸಾಂದ್ರ ಪ್ರಕಾಶಂ ಗೋಪೇಶು ತ್ವಂ ವ್ಯಲಾಸೀ ನ ಖಲು ಬಹುಜನೈ ತಾವದಾ ವೇದಿತೋ ಭೂ ದೃಷ್ಟ್ವಾ ಧತ್ವಾಂ ತದೇದಂ ಪ್ರಥಮಮುಪಗದೇ ಪುಣ್ಯಕಾಲೇ ಜನೌಘಾಗ ಪೂರ್ಣಾನಂದ ವಿಪಾಪಾಗ ಸರಸಮಭಿಜಗುಗು ತ್ವತ್ಕೃತಾನಿ ಸ್ಮೃತಾನಿ ಚಾಣೂರೋ ಮಲ್ಲವೀರಸ್ತದನು ನೃಪಗಿರ ಮುಷ್ಟಿಕೋ ಮುಷ್ಟಿಶಾಲಿ ತ್ವಾಂ ರಾಮಂ ಚಾಭಿಪೇತೆ ಝಟ ಝಟಿತಿ ಮಿಥೋ ಮುಷ್ಟಿಪಾತ ಅತಿರೂಕ್ಷಂ ಉತ್ಪಾತ ಪಾತನಾಕರ್ಷಣ ವಿವಿಧರಣಾನ್ಯಾಸತಾಂ ತತ್ರ ಚಿತ್ರಂ ಮೃತ್ಯೋ ಪ್ರಾಗೇವ ಮಲ್ಲ ಪ್ರಭುರಗಮದಯಂ ಭೂರಿಶೋ ಬಂಧ ಮೋಕ್ಷಾನ್ ಹಾಧಿಕಷ್ಟಂ ಕುಮಾರೌ ಸುಲಲಿತ ವಪುಷೌ ಮಲ್ಲವೀರೌ ಕಠೋರೌ ನ ದ್ರಕ್ಷ್ಯಾಮೋ ವ್ರಜಾಮಸ್ತ್ವರಿತಮಿತಿ ಜನೆ ಭಾಷಮಾಣೇ ತದಾನೀ ಚಾಣೂರಂ ತಂ ಕರೋತ್ ಬ್ರಾಹ್ಮಣ ವಿಗಳದ ಸುಂಬೋಧಯಾಮಾಸಿ ಧೋರ್ವ್ಯಾ ಪಿಷ್ಟೋ ಭೂನ್ ಮುಷ್ಟಿಕೋಪಿ ಋತಮಥ ಹಲಿನ ನಷ್ಟ ಶಿಷ್ಟೈರ್ದಧಾವೇ ಕಂಸ ಸಂವಾರ್ಯ ತೂರ್ಯಂ ಖಲಮದಿರವಿದನ್ ಕಾರ್ಯ ಮಾರ್ಯಾನ್ ಪಿತೃಂಸ್ತ ಅಹಂ ತುಂ ವ್ಯಾಪ್ತ ಮೂರ್ತೆ ಸ್ತವ ಚ ಸಮಶಿಷದ್ ದೂರಮುಚ್ಚರಣಾಯ ಹೃಷ್ಟೋ ದುಷ್ಟೋಕ್ತಿಭಿಸ್ವಂ ಗರುಡ ಇವ ಗಿರಿಂ ಮಂಚ ಮಂಜನ್ನು ದಂಚತ್ ಖಡ್ಗವ್ಯಾವಲ್ಗ ದುಸ್ಸಂಗ್ರಹಮಿ ಚ ಹಠಾತ್ ಪ್ರಾಗ್ರಹೀರೌಗ್ರಸೇನಿ ಸದ್ಯೋ ನಿಷ್ಪಿಷ್ಟ ಸಂಧಿಂ ಭುವಿ ನರಪತಿ ಮಾಪಾತ್ಯ ತಸ್ಯೋಪರಿಷ್ಟಾತ್ ತ್ವಯ್ಯಾಪಾತ್ಯೆ ತದೈವ ತ್ವದು ಪರಿಪತಿತಾನಾಕಿನಾ ಪುಷ್ಪವೃಷ್ಟಿಃ ಕಿಂ ಕಿಂ ಭ್ರೂಮಸ್ತದಾನೀಂ ಸತತಮಭಿಭಿಯ ತ್ವದ್ಗತಾತ್ಮಾ ಸಭೇಜೇ ಸಾಯುಜ್ಯಂ ತ್ವತ್ವಥೋತ್ಥ ಪರಮ ಪರಮಿಯಂ ವಾಸನಾ ಕಲನೆ ಮೇಹೆ ತದ್ಭ್ರಾತೃ ನಷ್ಟ ಪಿಷ್ಟ್ವಾ ದೃತಮಥ ಪಿತರೌ ಸನ್ನ ಮನ್ನುಗ್ರಸೇನಂ ಕೃತ್ವಾ ರಾಜಾನಮುಚ್ಚೈ ಯದುಕುಲಮಖಿಲಂ ಮೋದಯನ್ ಕಾಮದಾನೈ ಭಕ್ತಾನಾಮುತ್ತಮಂ ಚೋದ್ಧವಂ ಅಮರ ಗುರೋರಾಪ್ತ ನೀತಿಂ ಸಖಾಯಂ ಲಬ್ಧ್ವಾ ತುಷ್ಟೋ ನಗರ್ಯಾಂ ಪವನ ಪುರಪದೇ ರುಂಧಿ ಮೇ ಸರ್ವರೋಗಾನ್ ಸಾಂದೀಪನಿಮಥ ಚತುಷ್ಟಿ ಮಾತ್ರೈರಹೋಭಿಃ ಸರ್ವಜ್ಞಸ್ತ್ವಂ ಸಹ ಮುಸಲಿನ ಸರ್ವವಿದ್ಯಾ ಗೃಹೀತ್ವಾ ಪುತ್ರಂ ನಷ್ಟಂ ಯಮನಿಲಯನಾದಾಹೃತಂ ದಕ್ಷಿಣಾರ್ಥಂ ದತ್ವಾ ತಸ್ಮೈ ನಿಜ ಪುರಮಗಾಹ ನಾದಯನ್ ಪಾಂಚಜನ್ಯಂ
स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्रागिणोरुत्तमं तम् किञ्चामुष्मै परमसुहृदे भक्तपर्याय तासाम् भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रथिमपि शुनं गोकुलं प्राप्य सायम् त्वद्वार्ताभिर्बहुसरमयामासनन्दं यशोदाम् प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्यासमेयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन्नि च परभिदामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हरेनाथ पायाः आश्लेषाणाम् अमृतवपुषो हन्त ते चुम्बनानाम् उन्मादानाम् कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितललितं विश्लथत्केशपाशम् मन्दोद्भिन्नश्रमजलगणं लोभनीयं त्वदङ्गम् कारुण्याब्धे सकृतपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत्सोध विज्ञानगर्भैः भूयस्ताभिर्मुदितमधिभिः त्वन्मयीभिर्वधूभिः तत्तत्त्वार्ता सरसमनयत् कानिचिद्वा सराणि त्वत्प्रोद्यानैः सहितमनिशं सर्वतो गेहकृत्यम् त्वत्वार्तैव प्रसरति मिथस्सैव चोत्स्वापलापाग चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवम् दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षी येष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यादिति तव गिरासो करोण्यर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा दृष्टो गुरुपुरपते पाहि मामामयौघात् तदनुचिरं स्मरातुरायाः यातो भूः सुललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्याः प्रतिदिनवास सज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमथ सम्भ्रमकं प्रपयोधराम् विविधमाननमादधतीं मुदा रहसितां रमया च कृशे सुखम् पृष्टावरं पुनरसाववृणोत्वराकी
भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुध एव कामम् सामीप्यमस्त्वनिजमित्यपि न ब्रवीत् किम् ततो भवान् देवनिशा सुखासुचित् मृगे दृशम् ताम् निभृतम् विनोदयन् अदादुपश्लोक इति श्रुतम् सुतम् स नारदात् सात्वद तत्त्वविद्बभौ अक्रूरमन्दिरमिथोऽथ बलोऽथवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन एनम् विसृज्य विपिनागत पाण्डवेय वृत्तम् विवेदित तथा धृतराष्ट्रचेष्टाम् विघाताज्जामातुः परमसुहृतो भोजनृपतेः चरासन्धे रुन्धत्यनवधिरुषान्धे च मथुराम् रथाद्यैर्द्योर्लब्धैः कतिपयबलस्त्वम् बलयुतः त्रयोविंशत्यक्षौहिणि तदुपनीतम् समहृताः बद्धम् बलादथ बलेन बलोत्तरम् त्वम् भूयो बलोद्यमरसेन मुमोचितैनम् निःशेष दिग्जय समाहृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीम् भग्नः स लग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धम् त्वया व्यथित षोडश कृत्वयेवम् अक्षौहिणी शिव शिवास्य जघन्त विष्णो सम्भूय सैगनवति त्रिशतम् तदानीम् अष्टादशेश्य समरे समुपेयुषि त्वम् दृष्ट्वा पुरोथ यवनम् यवन त्रिकोट्या त्वष्ट्राविधाप्य पुरमाशुपयोधि मध्ये तत्राथ योगबलदः स्वजनाननैषीः पद्भ्याम् त्वम् पद्ममाली चकित इव पुरान् निर्गतो धावमानो नेच्छेषेनानुयातो वथ सुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्घ्र्याहतेन धृतमथ मुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्तः सुललित वपुषा तस्थिषे भक्तिभाजे ऐक्त्वा कोऽहम् विरक्तोऽस्मि अखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी आदेवेति स्तुवन्तम् वरविदति सुतम् निःस्पृहम् वीक्ष हृष्यन् मुक्तेस्तुल्याम् च भक्तिम् धुत सकलमलम् मोक्षमप्याशु दत्त्वा कार्यम् हिंसा विशुद्ध्यै तप इति च तदा प्राप्तलोक प्रतीत्यै तदनु मथुराम् गत्वा हत्वा च मुम् यवनाहृताम् मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयम् दर्पायास्मै प्रदाय पलायितो जलधिनगरीम् यातो वातालयेश्वर पाहि माम् त्रिदशवर्धकिवर्धितकौशलम् त्रिदश दत्त समस्त विभूतिमत् जलधिमध्यगतम् त्वमभूषयो नवपुरम् वपुरञ्चित रोचिषा ददुषिरेवत भूभृतिरेवतीम् हलभृते तनयाम् विधिशासनात् महितमुत्सव घोषमपूपुषः समुदितैर्मुदितैः सह यादवैः अथ विदर्भसुताम् खलु रुक्मिणीम् प्रणयिनीम् त्वयि देव सहोदरः स्वयमतिसत चेदि मही भुजे स्वतमसा तमसाधुमुपाश्रयन् शिरधृत प्रणया त्वयि बालिका सपदि काङ्क्षित भङ्ग समाकुल तव निवेदयितुम् द्विजमादिशत् स्वकदनम् कदनङ्ग विनिर्मितम् द्विजसुतोऽपि चतुर्णमुपाययौ तव पुरौ हि दुराश दुरासदम्
मुदम वाप च सादर पूजितः स भवता भवता पहृदा स्वयम् स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निज धीरता रहितया हितया प्रहितोऽस्म्यहम् तव हृदास्मि पुरैव गुणैरहम् हरति माम् किल चेदि नृबोधुना अयि कृपालय पालय मामिति प्रजगदे जगदे कपते तया अशरणाम् यदि माम् त्वमुपेक्षसे सपदि जीवितमेव जगाम्यहम् इति गिरासुतनोरदनोद्भृशम् सुहृदयम् हृदयम् तव कातरम् अकथयस्त्वमथैनमये सखे तदधिका मम मन्मथ वेदना नृपसमक्षमुपेत्य हराम्यहम् तदयिताम् दयिताम् असिते क्षणाम् प्रमुदितेन च तेन समम् तदा रथगतो लघु कुण्डिन मे इवान् गुरुमरुत्पुरनायक मे भवान् वितनुताम् तनुताम् निखिलापदाम् बलसमेत बलानुगतो भवान् पुरमगाहत भीष्मकमानितः द्विजसुतम् त्वतुपागमवादिनम् धृतरसा तरसा प्रणन्नामसा भुवनकान्तमवेक्ष्य भवद्वभुः नृपसुतस्य निशम्य च चेष्टितम् विपुलखेदजुषाम् पुरवासिनाम् सरुदितैरुदितैरगमन्निशा तदनुवन्दितुमिन्दुमुखी शिवाम् विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुताम् परिपूज्य च सादरम् मुहुरया च तत्पदपङ्कजे निपतिता पतिताम् तव केवलम् समवलोककुतूहलसङ्कुले नृपकुले निभृतम् त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरम् रुचिरञ्जित दिङ्मुख भुवनमोहनरूपरुचा तदा विवशिताखिल राचकदम्बया त्वमपि देव कटाक्ष विमोक्षणैः प्रमदया मदयाञ्च कृशे मनाक् वनुगमिष्यसि चन्द्रमुखीति ताम् सरसमेत्य करेण हरन् क्षणात् समधिरोप्य रथम् त्वमपाहृताः भुवि ततो निनतो द्विषाम् क्वनुगतः पशुपाल इति कृथा कृतरणाय दुभिश्च जिता नृपाः न तु भवानुदचाल्य ततैरहो पिशुनकैः शुनकैरिव केसरी तदनुरुक्मिणमागतमाहवे वधमुपेक्ष्य निबध्य विरूपयन् हृदमदम् परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसाम् प्रणयकौतुकजृम्भितमन्मथाम् अरमयः खलु नाथ यथा सुखम् रहसिताम् हसिताम् शूलसन्मुखी
വിവിധ നർമ്മഭിരേവമഹർനിശം പ്രമദമാകലയൻ പുനരേ കദാ ഋജുമദേഹ് കില വക്രഗിരാ ഭവാൻ പരതനോരതനോ ദതിലോലതാം തദധികൈരഥലാലന കൗശലൈഃ പ്രണയിനീമധികം സുഖയന്നിമാം അയി മുകുന്ദ ഭവചരിതാനി നഃ പ്രഗദതാം ഗദദാന്തിമപാകുരു. തത്രാജിതസ്വമധനുദ്ധവ തർക്കലബ്ധം ദിവ്യം ശമന്തകമണിം ഭഗവന്നയാചീഹി തത്കാരണം ബഹുവിധം മമ ഭാതി നൂനം തസ്യാത്മജാം ത്വയിരതാം ചലതോ വിവോഢും അദത്തം തം തുഭ്യം മണിവരമനേനാൽപമനസാ പ്രസേനസ്തദ്ഭ്രാതാ കളഭുവിവഹൻ പ്രാപമൃഗയാം അഹന്നേനം സിംഹോ മണിമഹസി മാം സഭ്രമവശാത് കപീന്ദ്രസ്തം ഹത്വാ മണിമപി ച ബാലായ ദദിവാൻ ശശംസുത്സത്രാചിത് ഗിരമനുജനാസ്ത്വാം മണിഹരം ജനാനാം പീയൂഷം ഭവതി ഗുണിനാം ദോഷകണിക തതഃ സർവജ്ഞോപി സ്വജനസഹിതോ മാർഗണപരഃ പ്രസേനം തം ദൃഷ്ട്വാ ഹരിമപി ഗതോ ഭൂഹു കപി ഗുഹാം ഭവന്തമവിതർക്കയന്നതിവയാഃ സ്വയം ചാം ഭവാൻ മുകുന്ദ ശരണം ഹി മാം കൈഹരോധുമിത്യാലപന് വിഭോ രഘുപതേ ഹരേ ജയ ജയേത്യലം മുഷ്ടിഭിഃ ചിരം തവ സമർച്ചനം വ്യഥിത ഭക്ത ചൂടാമണിഃ ബുദ്ധ്വാഥ തേന ദത്താം നവരമണീം വരമണീം ച പരിഗൃണ്ണന് അനുഗൃണ്ണന്നമുമാഗാഹ സപദി ച സത്രാജിതേ മണിം പ്രാദാഹ തദനു സഖലും വ്രീഡാലോലോ വിലോല വിലോചനാം ദുഹിതരമഹോ ധീമാന് ഭാമാം ഗിരൈവ പരാർപ്പിതാം അതിതമണിനാ തുഭ്യം ലഭ്യം സമേത്യ ഭവാനപി പ്രമുദിതമനാഹ തസ്യൈവാദാന്മണിം ഗഗനാശയഃ പ്രീളാകുലാം രമയതി ത്വയി സത്യഭാമാം കൗന്തേയദാഹ കഥയാഥ കുരൂന് പ്രയാതേ ഹീ ഗാന്ധിനേയ കൃതവർമ്മഗിരാ നിപാത്യ സത്രാജിതം ശതധനുർമണിം ആജഹാര ശോകാത് കുരൂനുപഗതാമവലോക്യ കാന്താം ഹത്വാ ദ്രുതം ശതധനും സമഹർഷയസ്ത്വം രത്നേ സശങ്ക ഇവ മൈഥിലഗേഹമേത്യ രാമോ ഗതാം സമശിശിക്ഷ തഥാർത്ഥരാഷ്ട്രം അക്രൂര ഏഷ ഭഗവൻ ഭവതിച്ഛയൈവ സത്രാജിതഃ കുചരിതസ്യ യുയോജഹിംസാം അക്രൂരതോ മണിമനാ ഹൃതവാൻ പുനഃസ്ത്വം തസ്യൈവ ഭൂതിമുപധാതുമിതി ബ്രുവന്തി ഭക്തസ്ത്വയി സ്ഥിരതരഃ സഹി ഗാന്ധിനേയഃ തസ്യൈവ കാപഥമതി കഥമീശ ജാത വിജ്ഞാനവാൻ പ്രശമവാനഹമിത്യുദീർണം ഗർവം ധ്രുവം ശമയിതും ഭവതാ കൃതൈവ യാതം ഭയേന കൃതവർമ്മയുതം പുനസ്തം ആഹൂയ തദ്വിനിഹിതം ച മണിം പ്രകാശ്യ തത്രൈവ സുമ്പ്രതധരേ വിനിധായ തുഷ്യന് ഭാമാകുചാന്തരശയ പവനേശ പായാഹ. സ്നിഗ്ധാം മുഗ്ധാം സതതമപി താം ലാളയൻ സത്യഭാമാം യാതോ ഭൂയ സഹ ഖലു തയാ യാജ്ഞസേനീ വിവാഹം
पार्थ प्रीत्यै पुनरभिमनाग स्थितो हस्तिपुर्याम् शक्रप्रस्थम् पुरमभि विभो संविधायागतो भूः भद्राम् भद्राम् भवदवरजाम् कौरवेणार्थ्यमानाम् त्वद्वाचातामहृतगुहनामस्करी शक्रसूनुः तत्र क्रुद्धम् बलमनुनयन् प्रत्यगास्तेन सार्धम् शक्रप्रस्थम् प्रिय सखमुदे सत्यभामासहायः तत्र क्रीडन्नपि च यमुना कूलदृष्टाम् गृहीत्वा ताम् कालिन्दीम् नगरमगमः खाण्डव प्रीणिताग्निः भ्रातृत्रस्ताम् प्रणय विवशाम् देव पैतृष्वसेयीम् राज्ञाम् मध्ये सपति जहृषे मित्रविन्दाम् भवन्ति सत्याम् गत्वा पुनरुदवहो नग्नचिन्नन्दनाम् ताम् बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्राम् नाम प्रददुरथते देवसन्तर्दनाद्याः तत्सोदर्याम् वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरप्यकृतलवनम् तोयमात्राभिलक्ष्यम् लक्ष्यम् छित्त्वा शफरमवृथाः लक्ष्मणाम् अत्र कन्याम् अष्टावेवम् तव समभवन् वल्लभास्तत्र मध्ये शुश्रोतत्वम् सुरपदि गिरा भौम दुश्चेष्टितानि स्मृतायातम् पक्षि प्रवरमधिरूढस्त्वमगमो वहन्नङ्के वामामुपवनमिवाराधिभवनम् विभिन्दन् दुर्गाणि त्रुटितवृतनाशोणितरसैः पुरम् तावत् प्राग्ज्योतिषम् अकुरुथाशोणितपुरम् पुरस्त्वाम् पञ्चास्यो जलधिवनमध्यादुतपतत् स चक्रे चक्रेण प्रदलित शिरामङ्क्षु भवत चतुर्दन्तैर्दन्तावलपतिभिरिन्दान समरम् रथाङ्गेन छित्त्वा नरकमकरोस्तीर्ण नरकम् स्तुतो भूम्या राज्यम् सपदि भगदत्तेऽस्य तनये गजम् चैकम् दत्त्वा प्रजिखैतनागान्नि च पुरम् खलेनाबद्धानाम् स्वगतमनसाम् षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिम् च विपुलम् भौमापाहृतकुण्डलम् तददितेर्दातुम् प्रयातो दिवम् शक्राद्यैर्महितः समम् दयितया द्युस्त्रीषु दत्त ह्रिया हृत्वा कल्पतरुम् वृषाभिपतितम् जित्वेन्द्रमभ्यागमः तत्तु श्रीमदघोषयीदृशयीति व्याख्यातुमेवाकृथाः कल्पत्रुम् सत्यभामा भवन भुवि सृजन् द्विष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारम् विहित बहुवपुगूलालयन् केळिभेदैः आश्चर्यान्नारदालोकित विविध गतिः तत्र तत्रापि गेः भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि पातालयेश द्युम्नो रौक्मिणेयः स खलु तव कलाशम्बरेणाहृतस्तम् अत्वारत्या सहाप्तो निज पुरमहरद्रुक्मि कन्याम् च धन्याम् तत्पुत्रोधानिरुद्धो गुणनिधिरवहद्रोचनाम् रुक्मि पौत्रीम् तत्रो द्वाहे गतस्त्वम् न्यवधिमुसलिना रुक्म्यपि द्यूत वैरात् बाणस्य सा बलिसु तस्य सहस्रभागोः माहेश्वरस्य महिता दुहिता किलोष त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वम् स्वप्नेऽनुभूय भगवन् विरहातुराभूत्
योगिन्यतीव कुशला खलु चित्रलेख तस्या सखी विलिखति तरुणान शेषान् तत्र निरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात् कन्यापुरे दयितया सुखमारमन्तम् चैनम् कथञ्चन बबन्धुषि शर्वबन्धौ श्रीनारदोक्त तदुदन्त दुरन्तरोषैः त्वम् तस्य शोणितपुरम् यदुभिर्न्यरुन्धाः पुरीपालशैलप्रिय दुहितृनाथोऽस्य भगवान् समम् भूतम् व्रातैः यदुबलमशङ्कम् निरुरुधे महाप्राणो बाणो झटिति युयुधानेन युयुधे गुह प्रत्युम्नेन त्वमपि पुरहन्त्रा जघटिषे निरुद्धाशेषास्त्रे मुमुहुषि तवास्त्रेण गिरिशे धृता भूता भीताः प्रमथ कुलवीराः प्रमथिताः परास्कन्दस्कन्दः कुसुम शरबाणैश्च सचिवः सकुम्भाण्डो भाण्डम् नवमिव बलेनाशु बिभिदे चापानाम् पञ्चशत्या प्रसभमुपगते छिन्न चापेथ बाणे व्यर्थे याते समेतो ज्वरपतिरशनैः अज्वरित्वज्वरेण ज्ञानी स्तुत्वाध दत्त्वा तव चरितजुषाम् विज्वरम् सज्वरोगात् प्रायोऽन्तर्ज्ञानवन्तोऽपि च बहु तमसा रौद्रचेष्टा हि रौद्राः बाणम् नानायुधोग्रम् पुनरभिपतितम् दर्पदोषाद्वितन्वन् निर्लूनाशेषदोषम् सपदि बुबुधुषा शङ्करेणोपगीतः तद्वाचाशिष्टबाहुद्वितयमुभयतो निर्भयम् तत्प्रियम् तम् मुक्त्वा तत्तत्तमानो निजपुरमगमः सा निरुद्धः स घोषः मुहुस्तावच्छक्रम् वरुणमजयो नन्दहरणे यमम् बालानीतौ दवदगनपाने अनिलसखम् विधिम् वत्सस्ते गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते द्विजरुषा कृकलासवबुर्धरम् नृगनृपम् त्रिदिवालयमापयन् निज जने द्विज भक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। रामेथ गोकुलगते प्रमदा प्रसक्ते भूतानुपेतयमुनादमने मदान्धे स्वैरम् समारमति सेवकवादमूढ दूतम् न्ययुङ्क्त तव पौण्ड्रगवासुदेवः नारायणोऽहमवतीर्णयिगास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्य तानि शरणम् व्रजमामिति त्वाम् दूतो जगाद सकलैर्हसितः सभायाम् दूतेऽथ यातवति यादव सैनिकैस्त्वम् यातो ददर्शिथ वपुः किल पौण्ड्रकीयम् तापेन वक्षसि कृताङ्कम् अनल्पमूल्य श्रीकौस्तुभम् अगरकुण्डलपीतचेलम् कालाय संनिज सुदर्शनमस्य तोऽस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षम् चकर्थिथममर्दिथ चास्य सेनाम् तन्मित्र काशिप शिरोऽपि चकर्थ काश्याम् जाड्येन बालक गिरापि किलाहमेव श्रीवासुदेव इति रूढमधिश्चिरम् सह सायुज्यमेव भवदैक्यधियागतोऽभूत् को नामकस्य सुकृतम् कथमित्यवेयात् काशीश्वरस्य तनयोध सुदक्षिणाख्यः सर्वम् प्रपूज्य भवते विहिताभिचारः कृत्यानलङ्कमभिबाणरणदिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत्
ताळप्रमाण चरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वम् पार्श्वस्थमाशु विससर्जितः कालचक्रम् अभ्यापतत्यमित धाम्नि भवन्महास्त्रे हा हेति विस्तृतवती खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिणचेष्टितम् तम् पुप्लोषचक्रमपि काशीपुरीमथाक्षीत् स खलु विविदो रक्षोघाते कृतोपकृतिः पुरा तव तु कलया मृत्युम् प्राप्तुम् तदा खलताम् गतः नरकसचिवो देशक्लेशम् सृजन्नगरान्तिके झटिति हलिना युध्यन्नद्धापपाततलाहतः साम्बम् कौरव्यपुत्री हरणनियमितम् सान्त्वनार्थी कुरूणाम् यातस्तद्वाक्य रोषो धृतकरिनगरो मोचयामास रामः देघात्याह पाण्डवेयैरिति यदु पृतनाम् नामुचस्त्वम् तदानीम् तम् त्वा दुर्बोधलीलम् पवनपुरपते तापशान्त्यै निषेवे क्वचिदथ तपनोपरागकाले पुरिनिदधत्कृतवर्म कामसूनु यदुकुलमहिळावृतः सुतीर्थम् समुपगतोऽसि समन्त पञ्चकाख्यम् बहुतर जनताहिताय तत्र त्वमपि पुनन्विनिमज्य तीर्थतोऽयम् द्विजगण परिमुक्त वित्तराशिः सममिळथः कुरु पाण्डवादिमित्रैः तव खलु दयिता जनैः समेत द्रुपद सुता त्वयि गाढ भक्तिभार तदुदित भवदाहृति प्रकारैः अतिमुमुदे सममन्य भामिनीभिः तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुपगम्यमानयित्वा चिरतर विरहातुराङ्गरेखाः पशुपवधुः सरसम् त्वमन्वयासीः सपदि च भवति क्षणोत्सवेन प्रमुषितमानहृदाम्नि तम् विनीनाम् अतिरस परिमुक्त कञ्चुलीके परिचय हृत्य तरे कुचेन्यलैषीः रिपुजन कलहैः पुनः पुनर्मे समुपगदैरियति विलम्बनाभूत् इति कृत परिरम्भणे त्वयि द्राग् अतिविवशा खलु राधिका निलिल्ये अपगत विरहम् यथास्तदाताः रहसि विधाय ददाथ तत्त्वबोधम् परमसुखचिदात्मकोऽहमात्मा इत्युदयदुवस्फुटमेव चेतसीति सुखरस परिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवतमुतः परन्तु तासाम् परमसुखैक्यमयी भवद्विचिन्त मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि पृच्छ्यमानैः त्वयि सति किमिदम् शुभान्तरैरिति उरुहसितैरपि याचितस्तदासौ सुमगदीयजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदु जनमहिता स्त्रिमासमात्रम् भवदनुशङ्करसम्पुरेव भेजुः व्यपगमसमये समेत्य राधाम् दृढमुपगूह्य निरीक्ष्य वीतखेदाम् प्रमुदित हृदयः पुरम् प्रयातः पवनपुरेश्वर पाहि माम् गदेभ्यः
ततो मगधभूभृता चिरनिरोध संक्लेशितम् शताष्टकयुतायुतद्वितयमीश भूमिभृताम् अनाथशरणाय ते कमपि पूरुषम् प्राहिणोत् अयाचत समागथ क्षपणमेव किम् भूयस इयासुरभिमागधम् तदनु नारदो दीरितात् युधिष्ठिरमघोद्यमादुभयकार्यपर्याकुलः विरुद्ध जैनो द्वरादुभय सिद्धिरित्युद्धवे शशं सुषिणिजैः समम् पुरमियेथ यौधिष्ठिरीम् अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीम् भवदपाङ्ग संवर्धितैः श्रियम् निरुपमाम् वगन्नगः भक्तदासायितम् भवन्तमहिमागधे प्रगितवान् स भीमार्जुनम् गिरिव्रजपुरम् गतास्तदनु देवयूयम् त्रयो यया च समरोत्सवम् द्विजमिषेण तम् आगतम् अपूर्ण सुकृतम् त्वम् पवनजेन सङ्ग्रामयन् निरीक्ष्य सह जिष्णुना त्वमपि राज युद्ध्वा स्थितः अशान्त समरोधतम् विटप पाटना संज्ञया निपात्य जरसस्सुतम् पवनजेन निष्पाटितम् विमुच्य नृपतिर्मुदा समनुगृह्य भक्तिम् पराम् दिदेशिथ गत स्पृहानपि च धर्मगुप्त्यै भुवः प्रचक्रुषि युधिष्ठिरे तदनुराजसूयाध्वरम् प्रसन्नभृतकी भवत् सकल राजकव्याकुलम् त्वमप्ययि जगत्पते द्विजपदावने जातिकम् चकर्थ किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवन कर्मणि प्रवरमग्र्यपूजाविधिम् विचार्य सह देववागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषम् भुवनमेव तृप्तिम् दधौ ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयति को जटः पशुपदुर्दुरूटम् वटुम् इति त्वयि स दुर्वचो विदति मुद्वमन्नासनात् उदापददुदायुधः समपतन्नमुम् पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरोदनुजतारिणा स्वारिणा जनुस्त्रितय लब्धया सतत चिन्तया शुद्धधीः त्वया स परमेकतामधृतयोगिनाम् दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खल स तु सुयोधनो धुतमनासपत्तश्रिया मयार्पित सभा मुखे स्थल जल प्रमाद भ्रमीत् तदा हसितमुत्थितम् द्रुपद नन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुजृम्भयन् धराभर निराकृतौ सपदि नाम बीजम् वपन् जनार्दन मरुत्पुरी निलय पाहि माम् आमयात् साल्वो भैष्मी विवाहे यदुबल विजितश्चन्द्रचूडाद्विमानम् विन्दन् सौभम् समायि त्वयि वसति कुरूंस्त्वत्पुरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तम् निरुन्दन् निखिल यदुभटैर्न्यग्रहीदुग्रवीर्यम् तस्यामात्यम् द्युमन्तम् व्यजनिज समरः सप्तविंशत्यगान्तम् तावत्त्वम् रामशाली त्वरितमुपगतः खण्डित प्राय सैन्यम् सौभेशम् तम् न्यरुन्धाः स च किल गदया शार्गमभ्रंशयते
मायातातं व्यहिंसीदपि तव पुरदस्तत्वया भिक्षणार्थम् नाज्ञायित्याहुरेके तदिदमवमतम् व्यास एव न्यषेधीत् क्षिप्त्वा सौभङ्गदा चूर्णितम् उदगनिधौ मङ्क्षु सर्वेऽपि चक्रेण उत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन्नभ्यमुञ्चत्यतां ते कौमोदक्याहतोऽसावपि सुकृतनिधिश्चैत्यवत्प्रापदैक्यम् सर्वेषामेव पूर्वम् त्वयि धृतमनसाम् मोक्षणार्थोऽवतारः त्वय्यायातेऽथ जाते किल कुरु सदसित्यूतके संयतायाः क्रन्तन्त्यायाज्ञसेन्याः सकरुणमघृताश्चेलमालामनन्ताम् अन्नान्तप्राप्त शर्वांश च मुनिजगिद द्रौपदी चिन्तितोऽथ प्राप्त शाकानमश्नन् मुनिगणमकृथाः तृप्तिमन्तम् वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सति वृथ फल्गुणेन त्वमेकः कौरव्ये दत्त सैन्यः करिपुरमगमो दौत्यकृत्पाण्डवार्थम् भीष्मद्रोणादिमान्ये तव खलु वचनेऽधिकृते कौरवेण व्यावृण्वन् विश्वरूपम् मुनि सदसि पुरीम् क्षोभयित्वागतोऽभूः जिष्णोस्त्वम् कृष्ण सूतः खलु समरमुखे बन्धुखाते दयालुम् खिन्नम् तम् वीक्ष्य वीरम् किमिदमयि सखे नित्य एकोऽयमात्मा को वध्यः कोऽत्र हन्त तदिगवदभयम् प्रोच्य मय्यर्पितात्मा धर्म्यम् युद्धम् चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपम् भक्तोत्तम् सेथ भीष्मे तव धरणि परक्षेपकृत्तिगसक्ते नित्यम् नित्यम् विभिन्दति आयुतसमधिकम् प्राप्त सादे च पार्थे निःशस्त्रत्वप्रतिज्ञाम् विजगदरिवरम् धारयन् क्रोधशालीव आधावन् प्राञ्जलिम् तम् नत शिरसमथो वीक्षमोदादपागाः युद्धे द्रोणस्य हस्ति स्थिररणभगतत्तेरितम् वैष्णवास्त्रम् वक्षस्याधत्तचक्रस्तगितरविमघाः प्रार्थयत् सिन्धुराजम् नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलम् कृतमौलिम् तत्रे तत्रापि पार्थम् किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीर्थगामि स खलु हलधरो नैमिष क्षेत्रमृच्छन् अप्रत्युत्थायि सूत क्षयकृत् अथ सुतम् तत्पदे कल्पयित्वा यज्ञघ्नम् बल्वलम् पर्वणि परिदनयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीम दुर्योधन रणमशमम् वीक्ष्ययाथः पुरीम् ते संसुप्त द्रौपदेय क्षपणः दधियम् द्रौणिमेत्य त्वदुक्त्या तन्मुक्तम् ब्राह्ममस्त्रम् समहृद विजयो मौळिरत्नम् च जह्रे उच्छित्यै पाण्डवानाम् पुनरपि च विशत्युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वम् धर्मौघम् धर्मसूनोः अभिदधदखिलम् छन्द मृत्युः स भीष्मः त्वाम् पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कळ ब्रह्मभूयम् संयाज्याधाश्वमेधैः त्रिभिरतिमहितैर्धर्मजम् पूर्णकामम् सम्प्राप्तो द्वारकाम् त्वम् पवनपुरपते पाहि माम् सर्वरोगात् कुचेला
नामाभवतः सतीर्थ्यतां गतः ससान्दीपनि मन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृगो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे पदवृत्तिलब्धये रमापति किं न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकन कौतुकाद्ययौ वहन् पटान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवाप निर्वृतिम् तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीचितं करे गृहीत्वा अकथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तु वर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्यमुष्टौ सकृदाशिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमात् रमा किदोपेत्यकरं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम् बता परे दुर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्यमदास्य दच्युतो वदामि भार्यां किमिदिं व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधिः पुनः क्रमात पश्यन्मणिति प्रमालयम् किं मार्ग विभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्टः सददर्श वल्लभाम् सखी परीतां मणिगेमभूषिताम् बुबोध च त्वत्करुणां महाद्भुताम् स रत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो अमृतं ययौ त्वमेव मापूरित भक्तवाञ्छितो मरुत्पुराधीश हर स्वमे गदान्